ॐ ईश्वराय स्वाहा, ॐ मायै स्वाहा, ॐ स्कन्दाय स्वाहा, ॐ विष्णवे स्वाहा, ॐ ब्राह्मणे स्वाहा, ॐ इन्द्राय स्वाहा, ॐ यमाय स्वाहा, ॐ कालाय स्वाहा, ॐ चित्रगुप्ताय स्वाहा, ॐ अग्नये स्वाहा, ॐ पृथिव्यै स्वाहा, ॐ विष्णवे स्वाहा, ॐ इन्द्राय स्वाहा, ॐ इन्द्राण्यै स्वाहा, ॐ प्रजापतये स्वाहा, ॐ पन्नगानाय स्वाहा, ॐ ब्राह्मणे स्वाहा, ॐ गणपतये स्वाहा, ॐ दुर्गायै स्वाहा, ॐ वायवे स्वाहा, ॐ आकाशाय स्वाहा, ॐ अग्नौ स्वाहा, ॐ इन्द्राय स्वाहा, ॐ अग्नये स्वाहा, ॐ यमाय स्वाहा, ॐ निरिदये स्वाहा, ॐ वरुणाय स्वाहा, ॐ वायवे स्वाहा, ॐ सोमाय स्वाहा, ॐ ईशानाय स्वाहा, ॐ ब्राह्मणे स्वाहा, ॐ अनन्ताय स्वाहा। प्रहाराणां कौसंवारिणं भवेत् तद्दैव विघातानां शान्तिर्भोगवारिणः शान्तिरस्तु। पूजा सुषोडश ज्ञानं समर्पयामि। अथ आहुति, अब आहुति देना है। ॐ गङ्गणपतये स्वाहा, ॐ गौर्यै स्वाहा, ॐ पद्मायै स्वाहा, ॐ सच्यै स्वाहा, ॐ मेधायै स्वाहा, ॐ सावित्र्यै स्वाहा, ॐ विजयायै स्वाहा, ॐ जयायै स्वाहा, ॐ देवसेनायै स्वाहा, ॐ सुधायै स्वाहा, ॐ स्वाहायै स्वाहा, ॐ।